श्रीमद्भागवतं 7வது स्कन्दं முதல் अध्यायम् अथ प्रथमोऽध्यायः राजोवाच समप्रियसुहृद्ब्रह्मन् भूतानां भगवान् स्वयम् इन्द्रस्यार्थे कथं दैत्या नवदीद्विषमो यथा न ह्यस्यार्थसुरगणैः साक्षान्निःश्रेयसात्मनः नैवासुरेभ्यो विद्वेषो नोद्वेगाशागुणस्य हि इति न सुमहाभाग नारायणगुणान् प्रति संशयसुमहाज्ञातस्तद्भवांश्चेतुमर्हति। श्रीशुक उवाच साधु पृष्टं महाराज हरिश्चरितमद्भुतं यद्भागवतमाहात्म्यं भगवद्भक्तिवर्धनम् गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः नत्वा कृष्णाय मुनये कथयिष्ये हरे कथाम् निर्गुणोऽपि ह्यजो व्यक्तो भगवान् प्रकृते परः स्वमाया गुणमाविश्य पाद्यापादकथां गतः सत्वं रजस्तमैति प्रकृते नात्मनो गुणाः न तेषां युगपद्राजन् ह्रास उल्लास एव वा जयकाले तु सत्त्वस्य देवर्षीन् रजसोऽसुरान् तमसो यक्षरक्षांसि तत्कलानुगुणो भजते ज्योतिरादिरिवा भाति सङ्घाता न विविच्यते विदन्यात्मानमात्मस्थं मतित्वा कवयोऽन्ततः यदा सिसृक्षुः पुर आत्मनः परो रजसृजत्येष पृथक् स्वमायया सत्वं विचित्रासुरिरंशुररीश्वरः शशिष्यमानस्तम ईरयत्यसौ कालं चरन्तं सृजतीश आश्रयं प्रधानापुंभ्यां नरदेव सत्यकृत् य एष राजन्नपि कालईशिता सत्वं सुरानीकमिवैधर्यत्यतः तत्प्रत्यनीकान् सुरान् सुरप्रियो रजस्तमस्कान् प्रेमिनोत्युरुष्टवः अत्रैवोदाहृतः पूर्वम् इतिहाससुरर्षिणा प्रीत्या महाक्रतो राजन् पृच्छते जातशत्रवे दृष्ट्वा महाद्भुतं राजा राजसूय महाक्रतो वासुदेवे भगवती सायुज्यं चेदि भुभुजः तत्रासीनं सुरऋषिं राजा पाण्डुसुतक्रतो पप्रच्छ विस्मितमना मुनीनां शृण्वतामिदम् युधिष्ठिर उवाच अहो अति अद्भुतं ह्यदुर्लभैर्घान्तिनामपि वासुदेवे परे तत्त्वे प्राप्तिश्चैत्यस्य विद्विषः एतद्वेदितुमिच्छामः सर्व एव वयं मुने भगवन्निन्दया वेनो द्विजैस्तमसि पातितः दमघोषासुतपाप आरभ्य कलाभाषणात् सम्प्रत्यमर्षि गोविन्दे दन्तवक्त्रश दुर्मतिः शपथो रसकृद्विष्णुं यद्ब्रह्म परमव्ययम् स्वित्रो न जातो जिह्वायां नान्धं विविशतुस्तमः कथं तस्मिन् भगवते दुरवग्राहधामनि पश्यतां सर्वलोकानां लयमीयतुरञ्जसा एतद्भ्राम्यति मे बुद्धि दीपार्षिरिव वायुना बृह्येदद्भुततमं भगवांस्तत्र कारणम् श्रीशुक उवाच राज्ञस्तद्वच आकर्ण्य नारदो भगवान् ऋषिः तुष्टप्राकथमाभाष्य शृण्वत्यास्तत्सदकथाः नारद उवाच
निन्दनस्तव सत्कारन् यत्कारार्थं कलेवरम् प्राधानपरयो राजन्न विविकेन कल्पितम् हिंसा तदभिमानेन दण्डपारुष्ययोर्यथा वैषम्यमिह भूतानां ममहमिति पार्थिव यन्निबद्धोऽभिमानोऽयं तद्वदात् प्राणिनां वदः तथा न यस्य कैवल्यात् अभिमानो अखिलात्मनः परस्य दमकर्तुर्हि हिंसा केनास्य कल्प्यते तस्माद्वैरानुबन्धेन निर्वैरेण भयेन वा स्नेहात् कामेन वा युज्यात् कथञ्चिन्नेक्ष्यते पृथक् यथा वैरानुबन्धेन मध्यस्तन्मयतामियत् न तथा भक्तियोगेन इति मे निश्चिता मतिः कीटपेशस्कृता रुद्ध गुड्यायां तमनुस्मरन् सम्भ्रमभययोगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवति मायामनुजयेश्वरे वैरेण पूतपाप्नास्तमापुरनुचिन्तया कामद्वेषाद्भयात् स्नेहाद् यथा भक्त्येश्वरमनः आवेशददगं हित्वा बहवस्तद्गतिं कथाः गोप्यकामद्भयात् कंसो द्वेषोच्चैध्यादयो नृपाः सम्बन्धात् वृष्णय स्नेहात् यूयं भक्त्या वयं विभो कथमोऽपि न वेन स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनाप्युपायेन मनः कृष्णे निवेशयेत् मातृश्वशेयो वैशद्यो दन्तवक्त्रश्च पाण्डव पार्षदप्रवरो विष्णोर्विप्रशापात् पदाच्युतौ युधिष्ठिर उवाच कीदृशः कस्य वा शापो हरिदासाभिमर्शनः अश्रद्धेय इव बाधी हरेरेकान्तिनां भवः देहेन्द्रियासु हीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बद्धमेतदाख्यातुमर्हसि नारद उवाच एकदा ब्रह्मणपुत्र विष्णोर्लोकं यदृच्छया सनन्तनादयो जग्मो शरन्तो भुवनत्रयम् पञ्चषड्धायनार्भाभा पूर्वेषामपि पूर्वजाः दिग्वासशिशून्मत्वा दिवास्तौ तान् प्रत्यषेद्धताम् अशपन् कुपिता एवं युवां वासं न चार्हतः रजस्तमोभ्यां रहिते पादमूले मधुद्विषः पापिष्टामासुरीं योनिं बालिसो यातमाश्वतः एवं शाप्तो स्वभवन्नात् पतन्तो ते कृपालुभिः प्राप्तो पुनर्जन्मभिर्वां तिर्भिर्लोकाय कल्पताम् जज्ञातेऽथोद्धिते पुत्रो दैत्यादानववन्दितो हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षो अनुजस्ततः हते हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याक्षोद्धरोद्धारे बिभ्रता सौकरं वपुः हिरण्यकशिपुपुत्रं प्रह्लादं केशवप्रियम् जिघां सुरकरोन्नानायातनां मृत्युहेतवे सर्वभूतात्मभूतं तं प्रशान्तं समदर्शनम् भगवत्तेजसा स्पृष्टं नाशाग्नोद्धन्तुमुद्यमैः ततस्तौ राक्षसो जातो केशिन्यां विश्रवत्सुतो रावणकुम्भकर्णश्च सर्वलोकोपतापनौ तत्रापि राघवो भूत्वा न्यहनच्छापमुक्तये रामवीर्यं श्रोष्यसि त्वं मार्कण्डेयमुखात् प्रभो
तावेव क्षत्रियो जातो मातृश्वस्रात्मजौ तव अधुना शापनिर्मुक्तो कृष्णचक्रहतां हसौ वैराणुबन्धतीव्रेण ध्यानेनाच्युतसात्मताम् नीतो पुनर्हरे पार्श्वं जग्मतोर्विष्णुपार्षदौ युधिष्ठिर उवाच विद्वेषादयिते पुत्रे कथमासीन्महात्मनि ब्रूहि मे भगवन् येन प्रह्लादस्याच्युतात्मता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरितोपक्रमे प्रथमोऽध्यायः। श्रीहरिये नमः। श्रीहरिये नमः। श्रीहरिये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्द। सद्गुरुनाथ महाराज की जय।